श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः वाच्यार्थः अभिधया बोध्यः लक्ष्यो लक्षणयामतः व्यङ्ग्यो व्यञ्जनया ताः स्युः तिस्रः शब्दस्य शक्तयः इति शब्दशक्तेः त्रैविध्यम् अधीतम्। अपि च वाच्यार्थः अभिधया बोध्यः इत्यस्य विवरणमपि दृष्टम्। संकेतः कथं गृह्यते, कुत्र गृह्यते इत्यस्मिन् विषये बहूनि मतानि सन्ति। तानि मतानि स्वस्वसिद्धान्तान् कथं प्रतिपादयन्ति इत्यादि विषयाः अपि अस्माभिः दृष्टाः। अन्ते व्यक्तेः उपाधिषु संकेतः गृह्यते, न व्यक्तौ आनन्त्यव्यभिचारदोषापातात् इति निर्णयः कृतः। तत्र आनन्त्यम् अनन्तस्य भावः, यस्य अन्त्यमेव नास्ति तत् अनन्तं, तस्य भावः आनन्त्यम्। व्यक्तौ शक्तिस्वीकारे, संकेतस्य स्वीकारे आनन्त्यदोषः कथं सम्भवति? अस्माकं पुरतः वर्तमानायां कस्याञ्चित् व्यक्तौ यदि संकेतः इष्टः अस्माकं, तर्हि सा व्यक्तिः एव संकेतिता इति यद्यपि उच्यते, तर्हि तस्यां व्यक्तौ एव संकेतः ग्राह्यः भवति। परन्तु जगति असंख्याः व्यक्तयः सन्ति। तासु सर्वासु अपि व्यक्तिषु पृथक् पृथक् रूपेण संकेतः करणीयः, कल्पनीयः भवति इति हेतोः व्यक्तीनाम् अनन्तत्वात् आनन्त्यरूपदोषः तत्र सम्भवति। द्वितीयः दोषः व्यभिचारदोषः। सः कथं सम्भवति? यदि गाम आनय इत्युक्ते गो व्यक्तिरेव उद्दिष्टा इति तु सत्यमेव। गोत्वजातिः उद्दिष्टा न भवति, अथवा गुणः क्रिया वा उद्दिष्टा न भवति इति तु सर्वे जानीमः। काचित् गोव्यक्तिः एव उद्दिष्टा भवति। किन्तु या गोव्यक्तिः अस्माभिः उद्दिष्टा गाम आनय इत्यत्र गोशब्देन, तस्यां व्यक्तौ वर्तमाना गोत्वजातिः अन्येषु गोषु अपि भवति। अतः व्यभिचारः दोषः। एवं व्यक्तौ संकेतग्रहणे आनन्त्यं व्यभिचारश्च दोषौ सम्भवतः इति व्यक्तौ संकेतः न ग्राह्यः इति तत्र निर्णयः कृतः। वस्तुतः मम्मटाचार्यः इतोपि एकं दोषं तत्र प्रस्तौति, विषयविभाग अप्राप्तिः इति। तस्य दोषस्य विषये विश्वनाथः किमपि न वदति। तत्र गौः, शुक्लः, चलः, डित्तः इत्येते शब्दाः चतुष्टयी शब्दानां प्रवृत्तिः इति महाभाष्यकारेण यदुक्तमस्ति, ते सर्वेपि शब्दाः एकामेव व्यक्तिमुद्दिश्य प्रयुज्यन्ते। एकामेव व्यक्तिमुद्दिश्य प्रयुज्यन्ते इत्यनेन ते सर्वे शब्दाः पर्यायशब्दाः इति वक्तव्यं भवति। यदि व्यक्तौ संकेतः स्वीक्रियते, किन्तु गौः इति जातिशब्दः, शुक्लः इति गुणशब्दः, चलः इति क्रियाशब्दः, डित्तः इति संज्ञाशब्दः,
इत्येवं रीत्या यदि उपाधौ संकेतः स्वीक्रियते, मया पूर्वस्मिन् पाठे तत्तु सविस्तरम् उक्तम्। गुणे कथं संकेतग्रहः, क्रियायां कथं, संज्ञायां कथम् इत्यादि रीत्या उपाधिषु संकेतग्रहणे सः दोषः न संभवति। एवं रीत्या उपाधिषु एव संकेतः ग्राह्यः इत्ययं विचारः सर्वैः अपि अंगीकृतः, विशेषतः आलङ्कारिकैः। एवं अभिधावृत्तिः कीदृशी, संकेतितार्थं कथं प्रतिपादयति, संकेतः कुत्र कुत्र गृह्यते, एवं इत्यादि विषयाः अस्माभिः ज्ञाताः। अभिधायाः अनन्तरं प्रयुज्यमाना शब्दशक्तिः भवति लक्षणा। तस्याः विषये इदानीं पश्यामः। लक्षणास्वरूपम् एवं प्रस्तौति विश्वनाथः। मुख्यार्थवादे तद्युक्तः यया अन्योर्थः प्रतीयते, रूढेः प्रयोजनाद्वासौ लक्षणाशक्तिरर्पिता इति। प्रथमतया अस्याः कारिकायाः अन्वयं पश्यामः। मुख्यार्थवादे तद्युक्तः अन्यः अर्थः, रूढेः प्रयोजनाद्वा यया प्रतीयते, असौ अर्पिता शक्तिः लक्षणा इति अन्वयः। अभिधा द्वारा प्रतिपाद्यस्य संकेतितार्थस्य बाधे, मुख्यार्थबाधे इत्यस्य सः अर्थः, मुख्यार्थः नाम संकेतितार्थः, तस्य बाधे सति अन्वयानुपपत्तौ वा तात्पर्यानुपपत्तौ वा सति। यतोहि केचन अन्वयानुपपत्तिं लक्षणाबीजं मन्यन्ते, केचन तात्पर्यानुपपत्तिं लक्षणाबीजं मन्यन्ते। केवलम् अन्वयानुपपत्तिः लक्षणाबीजमिति यदि उच्यते तर्हि काकेभ्यो दधिरक्ष्यताम् इत्यत्र लक्षणा न संगच्छते इति ते अभिप्रयन्ति। तात्पर्यानुपपत्तिः लक्षणाबीजमिति यदि अङ्गीक्रियते तर्हि अन्वयानुपपत्तिः अपि गतार्था भवति तत्र। अस्तु नाम अत्र तु मुख्यार्थबाधे इत्यस्य अन्वयस्य अनुपपत्तिर्वा तात्पर्यस्य अनुपपत्तिर्वा जाते सति तद्युक्तः नाम तेन मुख्यार्थेन सह सम्बद्धः। युक्तः इति शब्दः योगशब्देन निष्पन्नः। योग इत्यस्य युज् धातुना निष्पत्तिः पुनः सम्बन्धः इत्येव अर्थः। तेन तद्युक्तः नाम तेन सह सम्बद्धः, तेन इत्यस्य मुख्यार्थेन इत्यर्थः। अन्यः कश्चन अर्थः, मुख्यार्थभिन्नः अर्थः, रूढिं प्रयोजनं वा आश्रित्य, रूढेः प्रयोजनात् वा, एतस्य विवरणं तु अग्रे करिष्यामः। यया प्रतीयते, यया नाम यया शब्दशक्त्या प्रतीयते, सा अर्पिता शक्तिः लक्षणा, न तु सहजा शक्तिः अभिधा इव। मुख्यार्थबाधं समीकर्तुम् अर्पिता, आरोपिता शक्तिः लक्षणा इति उच्यते। अत्र ध्यातव्यं यत् मुख्य इत्यस्य अभिप्रायः कः इति। शब्दव्यापारात् यः अर्थे अव्यवधानेन गम्यते सः मुख्यः। संकेतितार्थः इति तु दृष्टमेव अस्माभिः। मुखस्य भावः मुख्यं, मुखं नाम आदिः अपि भवति, आरम्भः। मुख्यार्थस्य बाधः कथं जायते इति जिज्ञासायाः प्रशमनार्थम् एकम् उदाहरणं पश्यामः। गंगायां घोषः इति अस्ति कश्चन प्रयोगः। वस्तुतः जीवने प्रतिदिनमपि अस्माभिः लक्षणाप्रयोगाः बहवः क्रियन्ते।
परन्तु एष लक्षणाप्रयोगः इति वयं न जानीमः, यतोहि अस्माकम् अवधानं तत्र न गच्छति तावदेव। बहुत्र प्रयोगस्तु भवति। यः कोऽपि वञ्चकः आगतश्चेत् पश्यतु गोमायुः आगतः इति सङ्केतरूपेण उच्यते अस्माभिः, सीक्रेट् रूपेण। एवं लक्षणाप्रयोगस्तु बहु भवति। तथापि एकम् उदाहरणम् इदानीं पश्यामः। गङ्गायां घोषः इत्यस्मिन् वाक्ये गङ्गापदस्य मुख्यार्थः भवति प्रवाहः। गङ्गाशब्दः जलप्रवाहरूपम् अर्थं बोधयति अभिधाशक्त्या, यतोहि सङ्केतितः खलु अर्थः। किन्तु वाक्यार्थः न उपपद्यते। अस्य प्रयोगस्य मुख्यार्थः कथं भवति वाक्यस्य? गङ्गाप्रवाहे घोषः इति भवति। घोष इत्यस्य कः अर्थः? घोष आभीरपल्ली स्यात् इति कोशे उक्तमस्ति। आभीरजनानां वसति प्रदेशः उच्यते घोषः इति। सः भूप्रदेशः कथं गङ्गाप्रवाहे भवितुमर्हति? अतः घोषस्य अधिकरणं गङ्गाप्रवाहः न भवति। एवम् अधिकरणस्य अनुपपत्तिः, तेन मुख्यार्थबाधः जातः। तदा अस्माभिः समीकरणीयं खलु। मुख्यार्थबाधः यदि न समीक्रियते तर्हि तत्र बाधः तथैव तिष्ठति। वक्तुः विवक्षापर्यन्तम् अस्माभिः गन्तुमेव न शक्यते। अतः मुख्यार्थबाधः अवश्यं समीकरणीयः। तर्हि गङ्गायां घोषः इत्यत्र गङ्गाप्रवाहे घोषः इति मुख्यार्थबाधः यः जातः तस्य समीकरणं कथं क्रियते? एतादृशसन्दर्भे एव लक्षणाप्रयोगः आरोप्यते, लक्षणाव्यापारः आरोप्यते। अत एव पूर्वं कारिकायामपि तेन अर्पिता शक्तिः इत्युक्तम्। अभिधा केनापि न अर्प्यते न आरोप्यते, सहजा शक्तिः भवति। अस्य शब्दस्य अयमर्थः इति लोकसङ्केतम् आधारीकृत्य। किन्तु यत्र अभिधाशक्त्या प्राप्तः मुख्यार्थः बाधितः भवति, अनिवार्यतया तस्य मुख्यार्थबाधस्य समीकरणं तु करणीयमेव भवति। तदर्थं लक्षणाव्यापारः आरोप्यते। मम्मटाचार्यः एनां क्रियाम् आरोपिता क्रिया इति उक्तवान्। स एव अर्थः अत्र अर्पिता क्रिया इत्यत्रापि, अर्पिता शक्तिः इत्यत्र। तदा सः व्यापारः कुत्र आरोप्यते? गङ्गाशब्दे एव आरोप्यते, यतोहि तस्य शब्दस्य मुख्यार्थः एव खलु बाधितः। तेन तस्मिन्नेव शब्दे लक्षणाव्यापारम् आरोप्य तटः इत्यर्थः अस्माभिः गृह्यते। इदानीं वाक्यार्थः कीदृशः सञ्जातः? गङ्गा तटे घोषः इति वाक्यार्थः सञ्जातः। वाक्यार्थः उपपन्नश्च, अनुपपत्तिः गता। एतादृशप्रयोगः, एतत्तु लक्षणायाः केवलम् उदाहरणत्वेन मया उक्तम्। अग्रे लक्षणायाः बहवः भेदाः उक्ताः सन्ति विश्वनाथेन। तेषां समेषामपि उदाहरणानि अपि दत्तानि सन्ति। तत्र विवृतिपूर्वकं वयं पश्यामः। एवं मुख्यार्थबाधे तद्युक्तः यया अन्यः अर्थः प्रतीयते। एवं रीत्या लक्षणाव्यापारे प्रयुक्ते सति मुख्यार्थबाधः परिहृतः। केचन लक्षणाप्रयोगाः तत्रैव तिष्ठन्ति। कुत्र? मुख्यार्थबाधस्य परिहारे एव तिष्ठन्ति, अग्रे न गच्छन्ति। तादृशलक्षणाप्रयोगाः रूढिलक्षणाप्रयोगाः इत्युच्यन्ते, रूढिलक्षणा इत्युच्यते। तत्र इतोपि अग्रे किमपि न भवति। तस्य उदाहरणमपि अग्रे वयं पश्यामः। परन्तु गङ्गायां घोषः इत्येष प्रयोगः प्रयोजनमुद्दिश्य कृतः वर्तते। तेन तत्र किञ्चित् प्रयोजनमपि भवति।
तत्तु शीतत्वपावनत्वादीनाम् अतिशयरूपप्रयोजनं। तादृशं प्रयोजनमुद्दिश्य यत्र लक्षणाप्रयोगः क्रियते तत्र मुख्यार्थपादः यदि न परिह्रियते तर्हि किं भवति? वक्त्रा उद्दिष्टं प्रयोजनं ज्ञातुं न शक्नुमः वयम्। अत एव मुख्यार्थपादः परिहरणीयः। तदर्थं लक्षणाप्रयोगः लक्षणाव्यापारः आरोपणीयः। तदनन्तरमेव प्रयोजनं ज्ञातुं वयं शक्नुमः। एवं लक्षणाप्रयोगस्य वैशिष्ट्यं वर्तते। लक्षणायाः प्राधान्येन भेदद्वयम्। इदमिदानीं मया यदुक्तं रूढिलक्षणा प्रयोजनवती लक्षणा प्रयोजनवल्लक्षणा इत्यपि वदन्ति। स्थूलतया प्राधान्येन द्वौ भेदौ। तत्र रूढिः इत्यस्य कः अर्थः? परम्परया आगतः इत्यर्थः। जानन्ति भवन्तः शब्देषु रूढिशब्दाः इत्यपि सन्ति, केचन योगशब्दाः इत्यपि सन्ति। शब्दस्य रूढ्यर्थः भिन्नः भवति, योगार्थः भिन्नः भवति। योगार्थः व्युत्पत्तिपरकः अर्थः भवति, किन्तु रूढ्यर्थः परम्परया आगतः वर्तते। उदाहरणार्थं पंकज इति शब्दः अस्ति। पंके जातं पंकजम् इति योगार्थः। अनेन किं भवति? पंके यद्यद् जायते तत्सर्वमपि पंकजं भवति। परन्तु पंकजशब्दस्य रूढ्यर्थः कः? कमलम् इति। तेन पंकजशब्दस्य श्रवणसमनन्तरं रूढ्यर्थः यः वर्तते कमलमिति सैव अस्माभिः गृह्यते। अत एव योगाद् रूढिः बलीयसी इति कश्चन वाक्यप्रयोगः अस्ति। सा रूढिः परम्परया आगता। वस्तुतः रूढिलक्षणायां लक्षणाप्रयोगः अङ्गीकर्तव्यः न वा इति कश्चन वादः वर्तते। तद् वयम् अग्रे पश्यामः। कुत्रचित् प्रयोगे रूढिलक्षणा नास्ति इति विश्वनाथेन तत् प्रस्तुतमस्ति सः विचारः। अस्तु, परम्परया यः प्रयोगः आगतः स एव प्रयोगः यदि क्रियते तर्हि रूढिलक्षणा भवति। विश्वनाथेन दत्तम् उदाहरणं पश्यामः। कलिङ्गः साहसिकः इति कश्चन प्रयोगः, रूढिलक्षणाप्रयोगः इति तस्य उदाहरणं दत्तम्। इदानीं कलिङ्गशब्दस्य कः अर्थः? कलिङ्ग इति कस्यचित् देशस्य नाम। तेन कलिङ्गशब्दः अत्र देशवाची भवति। इदानीं तर्हि मुख्यार्थवादः सञ्जातः। कुतः? देशः नाम प्रदेशः, भूप्रदेशः। सः अचेतनः। साहसिकः कथं भवितुमर्हति? भवितुं नार्हति। अतः कलिङ्गदेशः साहसिकः इति यः मुख्यार्थः भवति अस्य वाक्यस्य, सः अत्र बाधितः। बाधितश्चेत् समीकरणीयश्चेत् लक्षणाव्यापारः आरोपणीयः एव। पश्यामः किं वदति विश्वनाथः इति। कलिङ्गादिशब्दः देशविशेषादिरूपे स्वार्थे असम्भवन्। स्वार्थः नाम स्वस्य अर्थः, मुख्यार्थः इत्यर्थः। असम्भवन् न सम्भवति, न अन्वेति। तदा किं भवति? यया शब्दशक्त्या स्वसंयुक्तान् पुरुषादीन् प्रत्याययति। स्वसंयुक्तान्, संयुक्त नाम संयोगसम्बन्धेन वर्तमानः। एकस्मिन् देशे बहवः जनाः वसन्ति। ते सर्वेपि जनाः देशेन सह संयोगसम्बन्धेन भवन्ति। अतः यदा लक्षणाप्रयोगः क्रियते अस्माभिः, लक्षणाशक्तिः आरोप्यते, तदा सा किं करोति? कलिङ्ग इति शब्दस्य कलिङ्गदेशे ये निवसन्ति पुरुषाः तान् लक्षयति। अनेन किं जातं?
कलिङ्गदेशीयः पुरुषः साहसिकः इति मुख्यार्थः समीकृतः। तेन मुख्यार्थवादः परिहृतः। इदानीं तर्हि तद्युक्तः इति उक्तं खलु। युक्तः इत्युक्ते कश्चन सम्बन्धः तत्र भवेदिति। संयोगः अत्र सम्बन्धः। संयोगो नाम अप्राप्तस्य या प्राप्तिः सैव संयोग ईरितः इति संयोगस्य एतद् दत्तं, लक्षणं दत्तम्। एतावत् पर्यन्तं यस्य सम्बन्धः न प्राप्तः इत्यपि अर्थः भवति, परन्तु यत्र वियोगः अपि भवितुमर्हति तत्र संयोगसम्बन्धः अङ्गीक्रियते। समवायादिसम्बन्धः तथा न। समवायादिसम्बन्धाः नित्याः भवन्ति। संयोगस्तु अनित्यसम्बन्धः। सदापि सः कलिङ्गदेशे एव भवति इति न। अन्यत्र कुत्रापि बहिः अपि गच्छेत् तदा कलिङ्गदेशेन सह संयोगसम्बन्धः न भवति तस्य। किन्तु कलिङ्गदेशे निवसति अयम् इति हेतोः कलिङ्गदेशेन सह संयोगसम्बन्धेन वर्तते, तेन स्वसंयुक्तान् पुरुषादीन् प्रत्याययति। तेन कलिङ्गदेशे वर्तमानाः पुरुषाः लक्ष्यन्ते। पुनः इयं रूढिलक्षणा। रूढिलक्षणा किमर्थं? रूढिलक्षणा नाम परम्परया एवमेव प्रयोगः कृतः। कलिङ्गदेशनिवासी साहसिकः इति केनापि न प्रयुज्यते। कलिङ्गः साहसिकः इत्येव उच्यते। वयं भारताः इति वदेम, भारतदेशनिवासिनः इत्यर्थः। एवमपि प्रयोगः भवति। रूढिलक्षणायां प्रयोजनं न भवति। अत एव रूढिलक्षणा प्रयोजनवती लक्षणा इति पृथगेव तस्य भेदः कृतो वर्तते। इदानीं पूर्वं यद् दृष्टम् अस्माभिः गङ्गायां घोषः इति प्रयोगः, तत्र गङ्गादिशब्दः जलमयादिरूपार्थवाचकत्वात् प्रकृते असम्भवन्। प्रकृते नाम तदेव अधिकरणत्वं न सम्भवति इति। घोषस्य अधिकरणत्वं प्रवाहस्य न सम्भवति। तेन गङ्गातटे घोषः इति तटार्थः लक्षितः। केन सम्बन्धेन लक्षितः? सामीप्यसम्बन्धेन लक्षितः। यतोहि प्रवाहस्य समीपे एव तटः भवति। तेन सामीप्यसम्बन्धेन तटार्थः अत्र लक्षितः। कथमेतत्? सम्बन्धिनं तटादिं बोधयति। सम्बन्धः प्रवाहे, तस्य सम्बन्धी तटः। एवं सम्बन्धसम्बन्धिनं। सा शब्दस्य अर्पिता, स्वाभाविकेतरा, ईश्वरानुद्भाविता वा शक्तिः लक्षणा नाम। सा वृत्तिः शब्दस्य अर्पिता, आरोपिता इति पूर्वमेव अस्माभिः दृष्टम्। पुनः स्वाभाविकेतरा, स्वाभाविकभिन्ना। तर्हि स्वाभाविकी शक्तिः का? अभिधा। तेन स्वाभाविकेतरा, अभिधा भिन्ना। ईश्वरानुद्भाविता, ईश्वरेण उद्भाविता शक्तिः अभिधा। तत्र अस्ति खलु अस्मात् पदाद् अयमर्थो बोद्धव्यः इति ईश्वरसङ्केतः शक्तिः इति। तेन ईश्वरसङ्केतः यत्र भवति तादृशसङ्केतः अत्र न भवति। लक्षणाप्रयोगे ईश्वरेण अनुद्भाविता। लोके संकेतम् अतिक्रम्य ईश्वर संकेतेन सह न सम्बद्धा, न उद्भाविता ईश्वरेण, एतादृशी शक्तिः लक्षणा नाम। पूर्वत्र हेतु रूढिः प्रसिद्धिरेव। पूर्वत्र इत्युक्ते कलिङ्गः साहसिकः इत्यस्मिन् प्रयोगे हेतुः कः? लक्षणा हेतुः रूढिः परम्परया आगतमिति उक्तं खलु मया। सा एव तत्र हेतुः भवति। उत्तरं नाम तदनन्तरं यदुक्तम् उदाहरणं गङ्गायां घोषः इति, तत्र गङ्गातटे घोषः इति प्रतिपादना अलभ्यस्य इति शीतत्वपावनत्वातिशयस्य बोधनरूपं प्रयोजनम्। गङ्गातटे घोषः इति प्रतिपादन अलभ्यस्य
इदानीम् अस्माभिः कश्चन सन्देहः अत्र अनुभूयते। कः सन्देहः? कः इत्युक्ते गङ्गायां घोषः इत्यस्य गङ्गातटे घोषः इत्यस्य च कः तादृशः भेदः वर्तते? गङ्गायां घोषः इति यः वदति तस्य तात्पर्यमपि गङ्गातटे घोषः इत्येव खलु। तर्हि गङ्गातटे घोषः इति वचनेन का हानिः? किमर्थं गङ्गायां घोषः इत्युक्त्वा तत्र मुख्यार्थबाधादि उद्भाव्यते इति कश्चन सन्देहः भवति। तस्य उत्तरं तेन एवम् उक्तम्। गङ्गातटे घोष इति प्रतिपादन अलभ्यस्य गङ्गातटे घोषः इति प्रयोक्तुं यद्यपि शक्यते तथापि तादृशं प्रयोगं त्यक्त्वा वक्ता गङ्गायां घोषः इति प्रयुङ्क्ते इत्यत्र किञ्चित् प्रयोजनमस्ति। तत् प्रयोजनं गङ्गातटे घोषः इति प्रयोगः यदि क्रियते तर्हि न भवति, न प्राप्यते। अत एव गङ्गातटे घोषः इति प्रयोगं त्यक्त्वा गङ्गायां घोषः इति प्रयोगः क्रियते। किं तत् प्रयोजनम् इत्युक्ते शीतत्वपावनत्व अतिशयस्य बोधनरूपं प्रयोजनं। शीतत्वपावनत्वादि अतिशयः घोषे तदा एव प्रतीयते यदा गङ्गायां घोषः इति प्रयोगः क्रियते। एतत् किञ्चित् विचारयामः। इदानीं गङ्गाप्रवाहे यदि शीतत्वपावनत्वादीनि भवन्ति तर्हि तटेपि भवन्त्येव खलु। सामीप्यसम्बन्धात् तत्रापि ते गुणाः सङ्क्रामन्ति, तटेपि भवन्ति। किन्तु प्रवाहे यादृश अतिशयेन भवन्ति तथा अतिशयेन तटे न भवन्ति। अत्र लोकस्यापि एकं प्रमाणमस्ति। किं प्रमाणं? जनाः गङ्गास्नानार्थं गच्छन्ति। यदि गङ्गाप्रवाहे वर्तमानानि शीतत्वपावनत्वादीनि तटेपि सन्ति तादृशप्रमाणेन तर्हि तटपर्यन्तमेव गत्वा आगन्तुं शक्यते खलु। गङ्गायां स्नातव्यं किमर्थम् इति प्रश्नः भवति। अस्य उत्तरमेव तथा वर्तते यत् गङ्गाप्रवाहे तटापेक्षया अधिकं शीतत्वम् अधिकं पावनत्वं च वर्तते इति। इतोपि एकम् उदाहरणं पश्यामः। अग्निः भवति। अग्निः साक्षात् अग्नौ औष्ण्यस्य यादृशः अतिशयः भवति तादृशः अतिशयः अग्नेः समीपे वर्तमाने प्रदेशे न भवति। अग्नेः समीपे वर्तमाने प्रदेशे वयं सुखेन गच्छामः, परन्तु अग्नौ सुखेन गन्तुं न शक्नुमः। औष्ण्यस्य अतिशयः भवति तत्र। तथैव अत्रापि गङ्गाप्रवाहस्य समीपे वर्तते इति हेतोः तटेपि शीतत्वपावनत्वादि भवत्येव। किन्तु प्रवाहे यादृशः अतिशयः अस्ति तादृशः अतिशयः तटे न भवति इत्यस्मात् हेतोः विश्वनाथः वदति गङ्गातटे घोषः इति प्रतिपादन अलभ्यस्य शीतत्वपावनत्व अतिशयस्य बोधनरूपं प्रयोजनम्। तटे केवलं शीतत्वपावनत्वादीनि भवन्ति, परन्तु प्रवाहे शीतत्वपावनत्वादीनाम् अतिशयः भवति। वक्त्रा उद्दिष्टं तदेव अतिशय। तादृश अतिशयस्य प्रतिपादनार्थं गङ्गायां घोषः इति प्रयुज्यते। गङ्गातटे घोषः इत्युक्ते तटे प्रवाहापेक्षया न्यूनत्वात् शीतत्वपावनत्वादीनाम् अतिशयस्य प्रतीतिः न भवति इत्येव तत्र हेतुः। अग्रे हेतुं विनापि यस्य कस्यचित् सम्बन्धिनः लक्षणे अतिप्रसङ्गः स्यात् इत्युक्तं रूढेः प्रयोजनाद्वापि इति। इदानीं रूढिं प्रयोजनं वा नास्ति इति चिन्तयामः। तथैव अन्यार्थः यत्र लक्ष्यते यस्य कस्यचित् सम्बन्धिनः अन्यार्थः यदि लक्ष्यते तत्रैव लक्षणा इति यदि उच्यते अस्माभिः तर्हि
संबंधिनः नाम शक्यार्थ संबंधयुक्तस्य लक्षणानाम् उदाहरणार्थं कमले चरणाघातं मुखं सुमुपिते अकरोत् इत्यादौ चरणाघातपदेन निर्जितत्वादि अर्थबोधने अतिप्रसंगः भवति। परन्तु लक्षणाप्रयोगः तत्रैव अङ्गीकरणीयः अस्माभिः यत्र रूढिर्वा प्रयोजनं वा वर्तते। अन्यतरमेव भवति। रूढिः यत्र अस्ति तत्र प्रयोजनं न भवति, प्रयोजनं यत्र अस्ति तत्र रूढिः न भवति। अस्य तात्पर्यं किम् इत्युक्ते प्रायः भवन्तः जानन्ति काव्यदोषेषु अन्यतमः कश्चन दोषः नेयार्थः इति। यदि रूढिरपि नास्ति प्रयोजनमपि नास्ति तर्हि नेयार्थरूप काव्यदोषः सम्भवति। इदमिदानीं मया यदुक्तम् उदाहरणं तस्मिन् उदाहरणे स एव दोषः वर्तते, नेयार्थदोषः। यतोहि तत्र चरणाघातपदेन निर्जितत्वार्थबोधने रूढिरपि नास्ति प्रयोजनमपि नास्ति। एतादृशप्रयोगेषु अतिव्याप्तिः मा भूत् इति हेतोः रूढिर्वा प्रयोजनं वा इति द्वयोः अन्यतरं तु अवश्यम् अङ्गीकरणीयम्। तयोः अन्यतरं यत्र वर्तते तत्रैव अस्माभिः लक्षणाप्रयोगः अङ्गीकरणीयः भवति। अत एव विश्वनाथेनापि रूढेः प्रयोजनात् वापि इत्युक्तम्। पूर्वं यदुक्तं मया कस्मिंश्चित् रूढिलक्षणाप्रयोगे वस्तुतः तत्र रूढिलक्षणा अस्ति वा न वा इति कश्चन भिन्नाभिप्रायः दृश्यते। कः प्रयोगः पश्यामः। केचित्तु कर्मणि कुशलः इति रूढौ उदाहरन्ति। केचित्तु इत्यनेन अत्र साक्षात् मम्मटाचार्यः एव गृहीतः। तेन एष एव प्रयोगः रूढिलक्षणायाः उदाहरणत्वेन दत्तः काव्यप्रकाशे। रूढिलक्षणायाम् उदाहरन्ति केचन। तेषाम् अयम् अभिप्रायः कुशान् लाति इति व्युत्पत्तिलभ्यः कुशग्राहिरूपः मुख्यः अर्थः प्रकृते असम्भवन् विवेचकत्वादि साधर्म्यसम्बन्धसम्बन्धिनं दक्षरूपमर्थं बोधयति इति तत्र रूढिलक्षणा संगच्छते इति मम्मटाचार्यादीनाम् अभिप्रायं प्रस्तौति। कुशान् लाति इति कुशलशब्दस्य व्युत्पत्तिपरकः अर्थः। व्युत्पत्तिपरकः अर्थः इत्युक्ते स एव मुख्यार्थः। कुशग्राहिरूपः मुख्यः अर्थः प्रकृते न सम्भवति। कर्मणि कुशलः इत्यनेन वाक्यस्य अर्थः कथं सञ्जायते? कर्मणि कुशान् लाति इति भवति। कथं संगच्छते? न संगच्छते। तेन कुशग्राहिरूपः मुख्यार्थः अत्र न सम्भवति। अत एव साधर्म्यसम्बन्धसम्बन्धिनं विवेचकत्वादि अङ्गीकृत्य विवेचकत्वसम्बन्धः अत्र कथं संगच्छते? इदानीं कुशान् भवन्तः दृष्टवन्तः स्युः। उभयपार्श्वेपि कण्टकानि भवन्ति। तेन कुशानाम् आदाने नाम लाने तत्र स एव शब्दः प्रयुक्तः कुशल इत्यत्र कुशान् लाति इति। लानं नाम आदानम् इत्यर्थः। अत्यन्तं विवेचकत्वम् अपेक्षते। यथा कर्तनावसरे कण्टकानि अस्माकं हस्ते सम्प्रक्तानि न स्युः तथा अत्यन्तं जागरूकतया कुशग्रहणं करणीयम्। किन्तु तादृशः अर्थः कुशलशब्दे कथं सम्भवति? विवेचकत्वं नाम कुशानाम् आदाने लाने यथा विवेचकत्वम् अपेक्षते कण्टकानि अस्माकं हस्तगतानि न स्युः तथैव प्रत्येकं कार्यस्य करणे अनुष्ठाने अस्माभिः तथा जागरूकतया भवितव्यं यथा तत् कार्यम् अस्मान् उत्तरकाले निन्दितान् वा किमपि अनिष्टं वा न कुर्यात्। प्रत्येकमपि कार्यम् अत्यन्तं विवेचनेन करणीयम्। इत्येतत् साधर्म्यम् अत्र स एव शब्दः प्रयुक्तः तेन विवेचकत्वादि साधर्म्यसम्बन्धसम्बन्धिनं। कुशानां लाने
यादृशं विवेचकत्वम् अपेक्षते तस्य साधर्म्यमस्ति कार्यकरणे यादृशं विवेचकत्वम् अपेक्षते इत्यत्र सादृश्यम् इत्यर्थः। तदा कः अर्थः भवति? दक्षरूपः अर्थः भवति। लक्ष्यते लक्षणाव्यापारेण कर्मणि दक्षः इत्यर्थः भवति। मुख्यार्थपादः परिह्रियते, प्रयोजनं किमपि नास्ति अत्र। परन्तु तदन्ये न मन्यन्ते, केचन न अङ्गीकुर्वन्ति कर्मणि कुशलः इत्यत्र रूढिलक्षणा अस्ति इति। एतावत्पर्यन्तं तत्र कर्मणि कुशलः इत्यत्र रूढिलक्षणा अस्ति इति अङ्गीकर्तॄणाम् अभिप्रायः दृष्टः अस्माभिः। इतः परं तद् ये न अङ्गीकुर्वन्ति तेषाम् अभिप्रायः कः इति पश्यामः। कुशग्राह्यरूपार्थस्य व्युत्पत्तिलभ्यत्वेपि दक्षरूपस्यैव मुख्यार्थत्वात्। पश्यन्तु, इदं किं वदन्नस्ति विश्वनाथः इति। इदानीं गङ्गायां घोषः इत्यत्र गङ्गाशब्देन प्रवाहरूपः अर्थः न बोध्यते, साक्षात् तटरूपार्थः बोध्यते इति वक्तुं शक्यते वा? न शक्यते। गङ्गा इत्युक्ते गङ्गाप्रवाहः एव अवश्यम् अस्माभिः ज्ञायते प्रथमतया। परन्तु तेषाम् अभिप्रायः एवमस्ति, कर्मणि कुशलः इत्यस्मिन् प्रयोगे कुशलशब्दस्य कुशान् लाति इति मुख्यार्थः कस्यापि मनसि न भासते। तं प्रयोगं श्रुत्वा कः अर्थः भासते तर्हि? निपुणः दक्षः इत्येव अर्थः भासते। पूर्वम् अभिधावृत्त्या संकेतितार्थः कथं भासते, कथं प्रतिपाद्यते इति वयं दृष्टवन्तः। अस्मात् पदात् अयमर्थो बोध्यः इति ईश्वरसङ्केतमाधृत्य तस्य शब्दस्य अव्यवधानेन सः अर्थः गृह्यते, सः संकेतितार्थः भवति। अत्र कुशलशब्देन अव्यवधानेन कः अर्थः गृह्यते अस्माभिः? निपुणार्थः गृह्यते, दक्षरूपार्थः गृह्यते। तर्हि स एव खलु मुख्यार्थः। यस्य शब्दस्य श्रवणेन यः अर्थः अव्यवधानेन गृह्यते अस्माभिः स एव मुख्यार्थत्वेन स्वीकरणीयः। केचन शब्दाः सन्ति, वयं जानीमः। इदानीं मण्डपः इति कश्चन शब्दः अस्ति। तत्र मण्डं पाति इति व्युत्पत्तिलभ्यः योगार्थः तस्य वर्तते। वस्तुतः स एव मुख्यार्थः तस्य। किन्तु मण्डपशब्दस्य मण्डं पाति इत्यर्थः कुत्रापि व्यवहारे नास्ति। लतामण्डपः इत्यादि अर्थः एव वर्तते। तेन मण्डप इत्यस्मिन् शब्दे उच्चारिते सति अथवा श्रुते सति मण्डं पाति इत्यर्थः यदि सर्वथा न भासते तर्हि सः संकेतितार्थः कथं भवितुमर्हति इति अस्माभिः विचारणीयः। कर्मणि कुशलः इत्यत्रापि स एव विचारः। कुशलशब्दस्य यद्यपि कुशान् लाति इति व्युत्पत्तिपरकः योगार्थः वर्तते, तथापि कुशलशब्दश्रवणे जाते सति अस्माभिः कुशान् लाति इत्यर्थः सर्वथा मनसि नोदेति। तम् अर्थं प्रति अस्माकं मनः न गच्छत्येव, झटिति गृह्णाति दक्षरूपमर्थम्। अत एव दक्षरूपार्थः मुख्यार्थः इत्येव अस्माभिः परिगणनीयः इति एतेषाम् अभिप्रायः वर्तते। अन्यद्धि शब्दानां व्युत्पत्तिनिमित्तम् अन्यच्च प्रवृत्तिनिमित्तम्। शब्दानां द्वयी गतिः भवति। व्युत्पत्तिनिमित्तम् अन्यत्, प्रवृत्तिनिमित्तम् अन्यत्। व्युत्पत्तिलभ्यस्य मुख्यार्थत्वे गौः शेते इत्यत्रापि लक्षणा स्यात्। यदि व्युत्पत्तिलभ्यः अर्थः एव मुख्यार्थः इति वयं वदेम तर्हि गौः शेते इत्यत्र लक्षणा अङ्गीकरणीया भवति। कुतः? गमेर् डोः इति गम् धातोः डो प्रत्ययेन व्युत्पादितः गोशब्दः गच्छति इति गौः इति गोशब्दस्य व्युत्पत्तिः भवति। तर्हि यः उपविष्टः, यः चर्वणां कुर्वन्नस्ति तादृशाः सर्वेपि गावः इति वक्तुं न शक्यते। यः गच्छन्नस्ति सः एव गौः भवति। पुनः ये गच्छन्तः भवन्ति सर्वेपि गौः इति शब्देन व्यवह्रियन्ते, एवम् आपत्तिः भवति। अत एव गौः शेते इत्यत्र लक्षणा अङ्गीकरणीया भवति इति हेतोः गोशब्दस्य शयनकालेपि
गौः इत्येव शब्दस्य प्रयोगात् तत्र लक्षणा तु नास्ति एव, परन्तु एवं यदि व्युत्पत्तिलभ्यः अर्थः एव मुख्यार्थः इति स्वीक्रियते तर्हि गौः शेते इत्यत्र गच्छन् सः पशुः शेते इत्यर्थः करणीयः भवति। तदा शयनकाले गौः इति शब्दस्य प्रयोगः कर्तुं न शक्यते, किन्तु शयनकालेपि गौः इति शब्दः वर्तते एव, प्रयुज्यते एव। एवं रीत्या व्युत्पत्तिपरकः अर्थः एव मुख्यार्थः इति वक्तुं न शक्यते। एवमेव निर्णयः एवं करणीयः यत् यस्य शब्दस्य श्रवणेन यः अर्थः झटिति गृह्यते स एव संकेतितार्थः भवति, मुख्यार्थः भवति इति यदि अङ्गीक्रियते अस्माभिः तर्हि कर्मणि कुशलः इत्यत्र कुशलशब्दस्य कुशां लातीति अर्थस्य ग्रहणं न भवति इति हेतोः दक्षरूपः अर्थः एव तत्र मुख्यार्थत्वेन परिगणनीयः भवति। तथा मुख्यार्थत्वेन परिगणिते सति तत्र लक्षणाप्रयोगः अङ्गीकर्तुं न शक्यते। तेन तत्र रूढिलक्षणा अस्ति इत्येष विचारः दूरीकृतः, अङ्गीकर्तुं न योग्यः इति विश्वनाथः अत्र प्रतिपादयति। एवम् अस्माभिः लक्षणव्यापारस्य विषये, लक्षणावृत्तेः विषये ज्ञातं, तस्याः लक्षणं किं, कदा प्रयुज्यते एवमित्यादि। अग्रे तस्याः बहून् भेदान् प्रतिपादयति विश्वनाथः। तेषां विषये वयम् अग्रिमपाठे पश्यामः। धन्यवादाः सर्वेभ्यः।